भवताम् आचार्यकक्ष्यापाठ्यक्रमे शक्तिलक्षणाव्यञ्जनाप्रकरणान्यधिकृत्य यत् पत्रमस्ति तस्मिन् पत्रे शक्तिप्रकरणमधिकृत्य भवता एतावत्पर्यन्तं त्रयः पाठाः श्रुताः त्रिषु पाठेषु प्रथमे पाठे शक्तिस्वरूपम् अधिकृत्य विचारः अवबुद्धः द्वितीये च तद्ग्राहकं किमिति शक्तिग्राहकमधिकृत्य विचारः कृतः तृतीये तु शक्तिविषये कौस्तुभमतनिरासः ज्ञातः तत्रैव प्रसङ्गे शब्दार्थयोः सङ्केतस्य अर्थात् तादात्म्यस्य स्वरूपं किं तन्मूलभूताभ्यासे प्रमाणं किम् इत्यादिविचारोऽपि ज्ञातः आहत्य पदपदार्थयोर्मध्ये वाच्यवाचक भावापरपर्याया शक्ति संबंध तस्य च ग्रहः ग्रह घटोयम् इति तादात्म्यात् अर्थात् संकेतात् भवति तस्य संकेतस्य मूलं शब्दार्थयोर्मध्ये विद्यमानः अभ्यासः सच अभ्यासः ईश्वरकृत एवेति पाठ त्रयस्य सारभूतः अंशः एतावत्पर्यन्तं भवता ज्ञातः इदानीम् अस्मिन् पाठे यतो हि गतपाठे भवता सङ्केतग्रहः शक्तिग्राहकः इति ज्ञातं घटोयम् इति तादात्म्यं यः सङ्केतो वर्तते स एव शक्तिं ग्राहयति इति भवता ज्ञातमस्ति

यद्यपि मया उक्तं सङ्केतग्रहप्रक्रिया इति प्रदत्तमस्तीति तथापि तादृशशीर्षकनिर्धारणे महान् क्लेशोऽस्ति यतोहि शीर्षक अनुगुणं विषयाः अस्मिन् पाठे न भवेयुः विगते पाठे शब्दार्थयोः तादात्म्याङ्गीकारे तस्य वाचकः प्रणवः इति षष्ठीघटितप्रयोगो न स्यात् इति दूषणमुद्भाव्य तत्परिहाराय आरोपिताभेदघटिततादात्म्यस्वरूपं स्वीकृतम् तथा सति अभेदस्य आरोपितत्वात् वास्तविकत्वाभावात् वास्तवं भेदमादाय षष्ठी उपपादयितुं शक्यते इति किन्तु प्रकृते पाठे तवम अभेद मादायापि स दोष परिहर्तुं शक्यते इत्यादिर्यभ्य संकेताख्य ग्रहः कथं जायते इति विचारःस्फोट विचारः तत्प्रसङ्गे वाक्यपदीय कारिकाणां विवरणं इत्यादिकं सर्वं पाठे अस्मिन् उपलब्धते तस्मात् संकेतग्रह प्रक्रिया इति शीर्षके सत्यपि

किमस्य पाठस्य शीर्षकम् इति निर्णये वस्तुतः क्लेशः अनुभूयत एव यत्किञ्चित् शीर्षके प्रदत्ते तत् श्रुत्वा पाठस्यास्य उद्देश्यानि अनुमातुमपि न शक्यन्ते यतोहि इदानीमेव मयोक्ता मयोक्तरीत्या पाठस्य उद्देश्यानि विभिन्नानि वर्तन्ते प्रासङ्गिकानि च वर्तन्ते एवञ्च अत्र पाठे छात्राः

విగతే పాఠే తాక్తన పాఠే తాదాత్మ్యస్వరుం నిష్కృష్య ప్రతిపాదితీ తత్స్వనిశ్చయ నృత్యేత్ తర్దాత్మ్యం ఇది శబ్దస్ అభేదే ప్రసిద్ధా శబ్దా తాదా్యమి శబ్దాభేద్యర్థే పర్యవసానం తిరిగి अग्निशब्दोच्चारणे मुखे दाहापत्तिः स्यात् अग्नीति वा वर्णानुपूर्व्याः तदर्थस्य अनलस्य च अभेदात् अतः तादात्म्यं नाम तद्भिन्नत्वे ता सति तदभेदेन प्रतीयमानत्वम् इति निष्कर्षः विगतेषु पाठेषु कृतः भवता ज्ञातश्च

अर्थोपि बौद्धः इति बौद्धार्थविषये बौद्धशब्दविषये महती विप्रतिपत्तिर् वर्तते शास्त्रज्ञानां तदधिकृत्य बौद्धपदार्थमधिकृत्य अग्रिमे अन्यस्मिन् प्रक अन्यस्मिन् प्रकरे नागेशः स्वयं विचारयिष्यति तदिस् तदिदानीमस्माकम् अप्रकृतोऽयं विषयः किन्तु प्रकृते एतावदपेक्षितं शब्दार्थौ द्विविधौ बौद्धबाह्यौ बौद्धौ चेति तत्र बाख्ययो हो शब्दार्थयोर् मध्ये न तादात्म्यं प्रतियते अपितु बौद्धयोरेव शब्दार्थयोः स्वीक्रियते स्वीकृतते तयोः मध्ये विद्यमानस्य तादात्म्यस्य वास्तवा भेदा घटितत्वे बिखतरन अस्ति यतो हि बौद्धयत्स्य बुद्धि देशस्थः इत्यर्थः नतु बुद्धो विषय इति यदि बुद्धो विषय इत्यर्थ स्यात् बाह्यस्यापि बुद्धिविषयत्वात् बौद्धः अर्थः इति स्वीकारेपि पुनः स एव दोषः तदवस्थ अतः बहिः देशस्थस्यैव अग्नेः दाहजनकत्वं दृष्टं न बुद्धिदेशस्थस्य अनलस्य तस्मात् तादात्म्यं वास्तवाभेदघटितं चेदपि न दोष इति ಪ್ರಕೃತೆ ಪಾಠೆ ನಿಪಯತಿ ನಗೇಶ ಬೌದ್ಧ ಪದಾರ್ಥಮಧಿಕೃತ್ಯ ವಿಸ್ತರೆಣ ಪ್ರಕಾರ ಪ್ರಕರಂತರ ನಿರೂಪಯತಿ ಪ್ರಕೃತೆ ಅನುಪಯುಕ್ತೇತಿ ಅನಾ ಪ್ರಸ್ತೂಯತೆ ಶಬ್ದರ್ಥೋ ತಮ್ಯಸ್ವೀಕಾರದೇವ ಪುರೋವರ್ತಿ ಡಿತ್ಥಂ ವೀಕ್ಷ್ಯ ಕೋಯಂ ನಾಮ ಜಿಜ್ಞಾಸ ಪ್ರಶ್ನ ಕ್ರಿಯೆ నామిజ్ఞాసయా ప్రశ్నస్ డిథోయమ్ ఉత్తరం చీయతేది శబ్దా తాదామ్యం న్యా అత్యంత భేదమాదాయ కశ్నస్ ఆకార్యాత్ ఉత్తరమని డిత్ ఇది అసలు నామ ఇవ్వ సత్తు నై దృశ్యస్మాత్వం వ్యవహారాద్రి शब्दार्थयो हो तादात्म्यम सिद्ध्यति अत्रेवं शंका भवति शब्दार्थयो हो वास्तव अभेद स्वीकारे बौद्धयो हो शब्दार्थयो हो वास्तव अभेद स्वीकारे अस्य अयमर्थः अस्यार्थस्य इदं पदम् इति षष्ठ्याः प्रयोगः कथम् यतो हि द्वयोः पदार्थयोः भेदे सप्त्येव षष्ठी यथा राज्ञः पुरुष इत्यादिषु दृष्टं नीलोघट इत्यादिषु भेदाभावः षष्ठ्यभावश्च दृष्टः एवं सति शब्दार्थयोः अभेदस्वीकारे अस्य अयमर्थः अस्यार्थस्य इदं पदम् इति षष्ठ्याः प्रयोगः कथम् इति चेत् श्रूयताम् शब्दार्थयो हो अभेद स्वीकार मात्रेण तयोर मध्ये यह वास्तविक स्वाभाविक कश्चन संबंध होती सच संबंध हो नैव त्यज्यते तम संबंध मदाय षष्ठी च उपाद्य अतएव तस्यायम वाचक तस्यायम वाच्य प्रयोग अभी संगछंते अत्र हरिणापी भर्तृहरिणापि वाक्यपदीये प्रतिपादितमस्ति यत् अस्यायं वाचको वाच्य इति षष्ठ्या प्रतीयते योगशब्दार्थयोः तत्त्वमप्यतो व्यपदिश्यते पुनः श्रावयामि अस्यायं वाचको वाच्य इति षष्ठ्या प्रतीयते योगशब्दार्थयोः तत्त्वमप्यतो व्यपदिश्यते इति कोऽर्थः अस्याः कारिकायाः

ತದಂತರ್ಗತೆಯ ತತ್ಮ್ಯ ವಾಸ್ತವೇದಘಟಿತೀರ್ಷಕ ಪ್ರತಾತಗ್ರಾಹಕ ನಿರ್ಣಯ ಕಂಕೇತಗ್ರಹ ಕಥಂ ಜಾತೆ ಇಂ ಪಶ್ಯಾತಸ್ತು ಪದ ಪದಾರ್ಥೋ ಇತರೆತರಾಭ್ಯಾಸೂಪ ಯೋಯಂ ಶೋರ್ಥ

तन्मतम अयुक्तम वृद्धव्यवहारा शक्तिग्रहो जायते न तो संकेत ग्रह यतो ही आप्तोपदेश वृद्धव्यवहारो संकेत पर्यायो इति नागेश सिद्धांत तरी स्वस्य ग्रह स्वयमेव कथं जायेत तस्मात् संकेत ग्रह प्रकारांतरेणैव जायते సంకేత్రహో నా వృద్ధవ్యవహార ఆప్తోపదేశ సంకేతా తస్మాత్ వృద్ధవ్యవహారా సంకేతగ్రహో జానికి కథనం అసంగతమే సత్ కనోక్తం వృద్ధవ్యవహార సం సంకేతం ఆప్తోపదేశ సంకేతం చేయభాష్యకృతాదీ సంవాద వర్త न्यायसूत्रमित्थमस्ति सामयिकत्वाच्छब्दादर्थसम्प्रत्ययस्य इति सूत्रव्याख्यानसन्दर्भे कोऽयम् समयो इति नाम इति प्रश्नं कृत्वा अस्य शब्दस्य इदमर्थजातमभिधेयम् अस्येदं नामधेयम् इत्यादिनियोगरूपः अस्माच्छब्दादयमर्थो बोद्धव्य इति नियोगश्चेति

वृद्धव्यवहारौ एवञ्च वृद्धव्यवहारस्यैव सङ्केतोनाम कः इति प्रश्नं प्रश्नङ्कृत्वा एतादृशवृद्धव्यवहार एव उत्तरत्वेन तत्र प्रदर्शितः तस्मात् स्पष्टं ज्ञायते यत् वृद्धव्यवहारः सङ्केतपर्यायः तस्मत् स्वेनेव स्वयं न ज्ञातुं शक्यते अतः वृद्धव्यवहारात् सङ्केतग्रहो नास्ति इति ఎవంరవ్యవహార అస్మాత్ పదాయమర్థో బోద్ధవ్య ఈశ్వరసేతో ప్రదర్శి సార అయమస్ సమయో నామక ప్రశ్నే భాష్యకృతృవ్యవహార ఈశ్వరవ్యవహార ప్రదర్శి తేను స్పష్టం జ్ఞాయత వృద్ధవ్యవహార సంకేతపరయాయవేత్రాహక

तद्वैशेषिकसूत्रव्याख्यातृभिः समाहितं यत् नकुलदंष्ट्रास्पृष्टा या काचिदौषधिः सा सर् सर्पविषहन्त्री इति आप्तोपदेशः तत्र सङ्केतत्वेन प्रदर्शितः तद्व्याख्यातृभिः अतः आप्ते आप्तोपदेशोऽपि सङ्केतपर्याय एव न तु सङ्केतग्राहकः एवञ्च न्यायसूत्रबलात् वैशेषिकसूत्रबलाच्च सङ्केतः आप्तोपदेशवृद्धव्यवहारपर्याय इति ज्ञायते अस्माच्च सङ्केतात् शक्तिग्रहो भवतीति स्वीकार्यं न तु नैयायकोक्तरीत्या अस्माच्छब्दादयमर्थो बोद्धव्यति ईश्वरसङ्केत एव शक्तिः इति सङ्केतस्य शक्तिबोधकत्वेन शक्तिरूपत्वाभावात्

पूर्वोक्त रीत्या विगतेषु प्रकरणेष निरूपित रीत्या अभ्यास एव संकेतग्राहकः इतिवंतव्यम् प्रियछात्राः नागेशस्य एषा शैली वर्तते यत् स्वेन उक्तं तत् सर्वं ऋषिवचनेन वा वाक्यपदीयवचनेन वा तस्तद्वत् सर्वत्र एव शैली दृष्टा एतावत्पर्यन्तं शक्ति प्रकरणे तद्वत् प्रकृते यदुक्तं सङ्केतो वृद्धव्यवहारश्च पर्यायौ न तु वृद्धव्यवहारात् सङ्केतग्रहः अपि तु वृद्धव्यवहारात् शक्तिग्रह एव अर्थात् वृद्धव्यवहाररूपसङ्केतग्रहात् शक्तिग्रह इति यदुक्तमेतावत् तत्रार्थे नागेशः बहूनां ऋषीणां संवादमपि प्रदर्शयति प्रथमतः न्यायवाचस्पतिकाराणां संवादं प्रदर्शयति इत्थमस्ति न्यायवाचस्पतिकाराणां पङ्क्तिः सर्गादिभवां महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतः सङ्केतः तद्व्यवहाराच्च अस्मदादीनां सुग्रहःसङ्केत इति पुनशृण्वन्तु कथमस्ति पङ्क्तिरिति सर्गादिभवां महर्षिदेवतानां ईश्वरेण साक्षादेव कृतःसङ्केतः तद्व्यवहाराच्च अस्मदादीनां सुग्रहस्सङ्केत इति महर्षिदेवतानाम् ईश्वरेण सङ्केतः ज्ञापितः तेषां ऋषिदेवतानां व्यवहारात् अस्मदादीनां ईश्वरसङ्केतग्रहो भवति येन ग्रहेण शक्तिरनुमातुं शक्यते इति वाचस्पक्तिग्रन्थस्याशयः ್ರಂಥ ಸ್ಪಷ್ಟ್ಯವಹಾರ ಸಂಕೇತಪರ್ಯಾ ಸಂಕೇತ ಈಶ್ವರೆಣ ಜ್ಞಾಪಿ ಮಹರ್ಷಿ ತದನು ಯೋಗವಾಚಸ್ಪತ್ಯ ಸಂವಾ ಪ್ರದರ್ಶಯತಿ ಯಾತೆಮ್ಯೆ ಶಕ್ತಿ ಸಂಸ अनादिकालाद् वर्तते सा च शक्तिः सङ्केतगम्या भवति न तु सङ्केतेव शक्तिरिति तथा चोक्तं योगवाचस्पत्ये सर्वे च शब्दाः सर्वार्थाविधानसमर्थाः इति सर्वैरर्थैः शब्दानां सम्बन्धः सर्वैरर्थैः शब्दानां सम्बन्धः ईश्वरसङ्केतस्तु प्रकाशकः इति సర్వాధాన సమర్థి సర్వాపితమ శబ్ద విద్యమానా శక్శ్వరసే ప్రకాశక ఇది స్పష్టమే యోగవాచస్పత్యే ఉంది శబ్ద అర్థనిరుపితక్ నిత్యస్వీకారా सङ्केतस्य तादृशशक्तिप्रकाशकत्वस्वीकारात् शक्तेश्च पदपदार्थसम्बन्धत्वस्वीकारादेव वैयाकरणा अपि नित्यः इति स्वीकुर्वन्ति तथा चोक्तं वाक्यपदीये नित्याशब्दार्थसम्बन्धाः समां नाताः महर्षिभिः सूत्राणां सानुतन्त्राणां भाष्याणां प्रणेतृभिरिति

ईश्वर संकेत तत्प्रकाशक स्वीकु किंतु सर्व शब्दानां सर्वाधानसाथ्यम कथम स्वीकर्त शक्य तथा सती सर्वेभ्यो शब्द सर्वाथ विषयक सत्यं खलु यदि सर्वे शब्दा सर्वाधानसमर्था ತೀರ್ ಸರ್ವೇ ಶಬ್ದಭ್ಯ ಸರ್ವಾರ್ಥವಿಷಯಕ ಪ್ರತೀತಿರ್ಬವತು ಘಟಶಬ್ದತ್ ಪಟವಿಷಯ ಪ್ರತೀತಿರ್ಬವತ್ತು ಪ್ರಶ್ನ ಅಶ್ಯ ಉದೇತ್ಯ ಪ್ರಶ್ನೆ ಉಚ್ಯತೆ ಶಬ್ ಅರ್ಥೈಸ್ ಸಂಬಂಧ ಯೋಗಿಗಮ್ಯವಸ್ಮಾಧಾರಣಪುರುಷಗಮ್ಯ ದೋಷ ಶಬ್ದನಾ ಅರ್ಥೈಸ್ ಸಹ ನಿತ್ಯೇ ಸಬಂಧೆ

पाठस्य आरम्भे एव प्रतिज्ञातं यत् पाठेऽस्मिन् बहूनां विषयाणां प्रसङ्गात् शीर्षकमेव निर्धारयितुं न शक्यते इति तदनुसृत्य प्रकृते योगिनां परारूपवाचः प्रत्यक्षत्वविचारः प्रवृत्तः प्रकृतपाठस्य परारूपवाचः प्रत्यक्षत्वविचारस्य च कः सम्बन्धः కంగతి ప్రశ్నాస్ బాహతే తస్మాత్ కంగతిరి కథయామి ప్రకృత పరారూపవాచ ప్రత్యక్ష విచారా సంగతిరితి చేర్వాచకమస్తి యోగవాచస్పప్తిబలాత్వత జ్ఞాతం సహ సంబ నిత్యోస్ తోగినామే గమ్య అతామే సర్వబ్దాయక ప్రతీతి ఇదనీ ప్రతిజ్ఞాత త్రదర్భే గ్రంథకృతం యొక్క యోగినామేబయ యోగబల ఉభయూపరాక్షా సర్వాతవిషయక ప్రతీతి జాయతే

ఏం పూర్ణత ప్రాసంగిమేత కథనం యోగి పరాప్రత్యక్షా పరారూపవాక్ ప్రత్యక్షాది తరారూపాయా వాచ యోగబల ప్రత్యక్ష తార్యభూతం శబ్దానాం ప్రత్యక్షత్వేపి అర్థప్రత్యక్ష సంబంధిద్వయ జ్ఞానాభావాత్ కథం సంబంధ ప్రత్యక్షం తేషాం ఇది ప్రశ్న అవశ్యం తాగేషేన తావంక్తం ఉభయ పరాక్షాయోగి సర్వాథవిషేక ప్రతీతి పరారూపాయా వాచ యోగబల ప్రత్యక్షం కథం జాయ్ ఎంతో తత్ర శబ్దానాం परारूपाया प्रत्यक्षारूपायाच प्रत्यक्ष तत्भूता शब्द प्रत्यक्ष न कि योगिना सर्वर्थविषयक प्रत्यक्ष कथं जायते एवं प्रत्यक्ष संबंधी दिए प्रत्यक्षाभा शब्द मध्ये विद्यम से संबंध से भी प्रत्यक्ष सैं प्रश्न इदानमशिष्टोस्टे तथ्य नामरूपे व्याकरणवाणी इति श्रुत्य कीदृशी श्रुतिः नामरूपे व्याकरवाणी इति श्रुत्य शब्दार्थयोः ब्रह्मरूपत्वेन उभयरूपत्वं परारूपवाग्ब्रह्मणः इति प्रतिपादितं वर्तते स्फोटात्मकब्रह्मण एव शब्दात्मकम् अर्थात्मकञ्च जगत् कार्यम् इति तदर्थः कारणाच्च अभिन्नं कार्यम् एवञ्च तदभिन्नाभिन्नस्य तदभिन्नत्वमिति नियमेन शब्दाभिन्ना परा वाक् तदभिन्नः अर्थः अतः शब्दाभिन्नोऽर्थ इति शब्दार्थयोः अभेदोऽपि सिध्यति तथा च एकस्य प्रत्यक्षे उभयोरपि प्रत्यक्षत्वात् सम्बन्धस्यापि प्रत्यक्षत्वं योगिनां ननु परारूपवाचः इदानीमुक्तरीत्या शब्दार्थ उभयात्मकत्वे योगिनां शब्दप्रत्यक्षे सति तदभिन्नार्थप्रत्यक्षमपि जायते इत्यादिरीत्या सम्बन्धप्रत्यक्षं योगिनाम् उपपादयितुं शक्यते किन्तु तत्रैव किं प्रमाणम् इति आशङ्कायां वाक्यपदीयमुद्धरतिग्रन्थकर्ता तथा चोच्यते वाक्यपदीये क्रियाशक्तिप्रधानायाः शब्दशब्दार्थकारणं प्रकृतेः बिन्दुरूपिण्याः शब्दब्रह्माभवत्परा क्रियाशक्तिप्रधानायाः शब्दशब्दार्थकारणं प्रकृतेः बिन्दुरूपिण्याः शब्दब्रह्माभवत्परा इति शब्दः शब्दार्थः शब्दशब्दार्थकारणं यत् शब्दब्रह्म वर्तते अर्थात् परारूपवाक् तत् क्रियाशक्तिप्रधानायाः बिन्दुरूपिण्याः प्रकृतेः अभवत् इति कारिकायाः अन्वयः कारिकाया अर्थस्तु शब्दतदर्थकारणं शब्दब्रह्म क्रियाशक्तिप्रधानायाः बिन्दुरूपिण्याः प्रकृतेः साङ्ख्यसिद्धायाः गुणत्रयात्मिकायाः अभवत् इति

बिन्दुपदवाच्या प्रकृतिः क्रियाप्रधानारूपान्तरेण परिणमनशीला तत एव बिन्दुपदवाच्यायाः परावागात्मकं शब्दब्रह्म अभवत् इति कारिकाया अर्थः ततश्च परात्मकाच्छब्दब्रह्मणः क्रमेण नामस्थूलात्मकं जगदभूदित्यर्थः एवञ्चस्माद्वाक्यपदीयग्रन्थात् स्पष्टमेव ज्ञायते यत् परारूपवाचः शब्दब्रह्मत्वं ततश्च नामरूपात्मकजगतः उत्पत्तिश्च अतः पूर्वोक्तरीत्या योगिनां प्रत्यक्षोपपादनं युज्यत एव इदानीम् एका शङ्का उदेति अस्तु एतावत्पर्यन्तं यत् प्रतिपादितं योगानां परारूपवाक्प्रत्यक्षात् तदभिन्नर्थप्रत्यक्षमपि भवति तदभिन्नकार्यभूतशब्दप्रत्यक्षं भवति इत्यादिकं सर्वं स्वीकुर्मः किन्तु शब्दब्रह्म तावत् यद्वर्तते तद् ता नित्यम् इति काचन प्रथा वर्तते भवता अस्मिन् प्रसङ्गे वाक्यपदीयकारिकानिरूपणावसरे बिन्दुरूपिण्याः प्रकृतितः शब्दब्रह्मा भवतु इति व्याख्यातम् अस्माभिः

प्रकृतग्रन्थस्य च का सङ्गतिरिति चेत् यदा योगिनां परावाक्प्रत्यक्षत्वोपपादनसन्दर्भे परावाचस्वरूपं प्रदर्शितं बिन्दुरूपिण्याः प्रकृते शब्दब्रह्मा भवदिति तदा इयमाशङ्का भवति यत् शब्दब्रह्मणः प्रकृतेः उत्पत्तिस्वीकारे यज्जन्यं तदनित्यमिति व्याप्त्या

वाचः शब्दब्रह्मणः परा पश्यन्ति मध्यमा वैखरीति शब्दप्रभेदानभिप्रदर्शयति एकैकां एक श्रुतिं पश्यामः तथा च श्रुतयः इत्थं वर्तन्ते सूक्ष्मामर्थेन अप्रविभक्ततत्त्वाम् एकां वाचमभिष्यन्दमानां तामन्ये विदुरन्यामिव च नानारूपामात्मनि सन्निकृष्टां प्राणापानां देवी वाग्वै नित्यं स्मतिष्ठति स्थानेषु विवृतो वायौ कृतपरकृतवर्णपरिग्रहा वैखरी वाक्प्रयोक्तॄणां प्राणवृत्तिनिबन्धनी केवलं बुद्ध्युपादानक्रमरूपानुपातिनी प्राणवृत्तिमनुक्रम्य मध्यमावाक्प्रवर्तते अविभागा तु पश्यन्ति सर्वतः संहृतक्रमा

एकैव किन्तु उपाधिभेदाद्भिद्यते इत्याशयेन श्रुतौ एकाम् इति शब्दः प्रयुक्तः अभिष्यन्दमानाम् इत्यस्य शब्दार्थरूपविशेषेण अभिव्यज्यमानाम् इत्यर्थः एवञ्च एकैव श्रुतिः एकैव वाक् शब्दार्थरूपेण अभिव्यज्यते इत्यर्थः पर्यस्यति अन्ये ताम् एकाम् ిన్నూపా ఆత్మని చిత్తే సన్నిష్టా విదు జాన ఏ కి వాక్ ఉపాధిభేదేన భిదే ఏ తహస్యం నీ తే నా పశ్యింది ప్రథమశ్రుతేథ ఏక్రతిపాదన నిత్యమతిపాదిత अतः भवत्येषा श्रुतिः वाचो नित्यत्वप्रदर्शने प्रमाणम् अनन्तरं याः श्रुतयोऽत्र प्रदर्शिताः ताः वाचः परा पश्यन्तीत्यादिभेदप्रदर्शनपराः तथा हि एवं भूता वाक् चतुर्विधा परा पश्यन्ती मध्यमा वैखरीति एवं भूता वाग् न एवं प्रथमश्रुतौ यदुक्तं शब्दार्थविशेषरूपेण अभिविद्यमाना वाक्या वर्तते స సార్వి వర్తతే పరా పశ్యంతీ మధ్యమా వైఖరీతి అత్ర అత్తర స్థూలవం బోధ్యం స్థూలక్రమేణ తాసాం అత్ర స్వూపా అదర్శి ప్రదర్శితావ్రథమం స్థూలతమా వైఖరీం వివృణోతి తస్య ప్రాణపానేత్యా సర్వేషాం ప్రాణినాం యోరంతరే మధ్యే వాగ్రూపాదేవీ నిత్యం తిష్టతి స్మ ప్రయోణవృత్తినిబంధిని ప్రాణవ్యాపారావ్యక్త వాక్స్థాన కంఠాదిషు వాయో వివృతే వివర్త ప్రాప్తే సతి కృతవర్ణపరిగ్రహా కకారాదివర్ణ రూపా పరశ్రవణగ్రాహ్యా వైఖరీ ಮಧ್ಯಮವಾಚಂ ವಿವೃೋತಿ ಕೇವಲ ಇೃತ್ವ್ಯಾಪಾರನುಸೃತ್ಯ ತತ್ತ್ಶಬ್ತವಿಶೇಷೋನಿಯ ಬುಧ್ಯಾ ವಿಷಯೀಕೃತ ಪರಶ್ರವಣಗ್ರಹಣಯೋಗ್ಯಾೂಕ್ಷ್ಮ ಮಧ್ಯಮ್ಯತೆ ಅವಿಭಗೇ ಪಶ್ಯಂತೀವಾಚ ವಿವೃೋತಿ ಅವಿಭಾ ಕಾರ್ಯಕಾರಣವಿ సర్వత సర్వసంహృతక్రమ వర్ణక్రమరహిత యోగి సమాధ సవికల్పకజ్ఞానవిషయీభూతావాక్ పశ్యంతీతి శబ్దేనా అభిధీయ అంతఃమూలాధారే స్వజ్యోతి అనపాయని అర్థా సూక్ష్మరూపా సూక్ష్మీ వాగ్లా వర్తతే సా పరా శబ్దేనాథా శ్రుతి

प्रसङ्गसङ्गत्या शब्दस्य नित्यत्वप्रतिपादके ग्रन्थान्तरे कैयटव्याख्यायां दोषमाशङ्क्य परिहरति नागेशः तथा च अयं प्रसङ्गः एवं वर्तते सिद्धे शब्दार्थसम्बन्धे इति एकं वार्तिकं तत्र सिद्धशब्दः नित्यपर्यायः कुत्र कुत्र तस्य अन्वयः इति प्रश्ने शब्दे अर्थसम्बन्धे इत्यत्र नित्यत्वार्थकसिद्धशब्दस्य अन्वयः इति कश्चन पक्षः तत्राशङ्का कृता यत् शब्दस्य नित्यत्वात् भवतु सिद्धे शब्दे इति अन्वयः किन्तु अर्थस्य अनित्यत्वात् अर्थेन सह सम्बन्धस्याप्यनित्यत्वं स्यात् तथा सति सिद्धे अर्थसम्बन्धे इति अन्वयः कथं युज्यते इति

संक्षेपेण अस्य पाठस्य सारं पश्यामः पाठोऽयम् एकं विषयम् अवलम्ब्य न प्रवृत्तः अपि तु प्रासङ्गिकविचाराः अधिकाः सन्ति अस्मिन् पाठे अग्निशब्दोच्चारणे दाहापत्तिवारणाय तादात्म्यम् आरोपिताभेदघटितं स्वीकर्तव्यम् इति विगते पाठे निरूपितं किन्तु प्रकृते पाठे शब्दार्थयोरुभयोरपि बौद्धत्वं स्वीकृत्य बुद्धो विद्यमानयोः तादात्म्यस्वीकारात् न दाहापप्तिः अतः वास्तवाभेदघटिततादात्म्यस्य स्वीकारेऽपि इति निरूपणेन आरब्धः तदनु वृद्धव्यवहारात् आप्तोपदेशाच्च सङ्केतग्रहो भवतीति केषाञ्चन मतमनूद्य दूषितम् సంకేత వృద్ధవ్యవహార ఆప్తోపదేశ పరీయా అత ఏభ్యో నేతగ్రహోవతి అవి శక్తిగ్రహేది అత్రే సామికశబ్దార్థంపృతసూత్రం న్యాయభాష్యకృతం ప్రమాణ ప్రదర్శితం తదను చ ఉయవాచస్పత్యోగవాచస్పత్య సంవాద ప్రదర్శి తత్సర్భే योगिना सर्वे शब्दे सर्वेभ्यो शब्देभ्य सर्वाथ विषयक प्रतीति कथम जायते इत्याशंक्य परावाच शब्द उभयूपवाद परावा योगबल शब्द प्रत्यक्षे जाते तदिन्न अर्थ से प्रत्यक्ष संभव निरूपित तत्रजसंदर्भे परावाच प्रसंग आगत श्रुतिस्मृति प्रमाणाभ्या सविस्तर शब्द ब्रह्मणश्च बराबर्शम्ति मध्यमा व्यक्ति भेदा हवनिता येते पाठस्यास्य सारभूता अम्शा ह इति सर्वेप्यम्शा ह छात्रे हि सम्यग्रहीता इति विश्वस्य अयम् पाठा विरम्यते नमस्कार